तत्त्वे सदा लीनं रामकृष्णसमाज्ञया यो धर्मस्थापनरतो त्रयम् नमस्कृत्य तदुक्तेः परिभावे च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। कृतसन्धेः किं सौस्थितिः समर्थानां प्रथमाद्वा इति अधिकारसूत्रे समर्थानां इत्युक्ते सामर्थ्यं कृतसन्धिकार्यत्वम् इति उक्तम्। यदि समर्थानामिति न स्यात्, कृतसन्धिकार्यत्वम् इति न स्यात्, तर्हि कुत्र दोषः इति चेत् सौत्थितिः इत्यत्र दोषः। सूत्थितस्य अपत्यं सौत्थितिः इति अत इन् इति सूत्रेण इन् प्रत्यये कृते सिद्ध्यति। तत्र सु उत्थित इत्यवस्थायां सवर्णदीर्घः करणीयो वा आदिवृद्धिर्वा इति चेत् तत्र आदौ परत्वात् आदिवृद्धौ प्रवृत्तायां सौ उत्थित इन् इति भवति, आवादेशे सावुत्थितिः इति स्यात्। अतः कृतसन्धेः एव षष्ठ्यन्तात् प्रातिपदिकात् अपत्यार्थे प्रत्ययो भवति इति वक्तव्यम् इति तस्य आशयः। समर्थपरिभाषया नेह समर्थः पदविधिः इति सूत्रमपि अत्र प्रवर्तते। तद्धितविधिः पदविधिः इति कृत्वा समर्थः पदविधिः इति सूत्रमपि प्रवर्तते। पदसम्बन्धीविधिः समर्थाश्रितो बोध्यः सामर्थ्यञ्च एकार्थीभावसामर्थ्यम् इति तत्र उक्तम्। इदानीं यदि समर्थपरिभाषा अत्र न प्रवर्तेत तर्हि वस्त्रम् उपगोः अपत्यं चैत्रस्य, नाम उपगोः वस्त्रं चैत्रस्य अपत्यम् इति अत्र वाक्यद्वयमस्ति। परन्तु वस्त्रमुपगोरपत्यं चैत्रस्य इत्यत्र उपगोः अपत्यमिति अस्ति खलु, उपगोः अपत्यमिति अस्ति खलु, तर्हि तस्यापत्यमिति सूत्रेण अत्र अण्प्रत्ययः भवति वा इति चेत् अस्मिन् वाक्ये उपगोः इत्यस्य अपत्यम् इत्यस्य च एकार्थीभावसामर्थ्यं नास्ति, परस्परम् अन्वयः नास्ति। अतः वस्त्रमुपगोः अपत्यं चैत्रस्य इत्यत्र उपगोः अपत्यम् इत्यर्थे अपत्यार्थे तद्धितप्रत्ययो न भवति। समर्थपरिभाषायाः कारणेन प्रथमात् किम् प्रथमात् इति किमर्थमुक्तं, समर्थानां प्रथमाद् वा इति उक्तं खलु,
समर्थानां प्रथमाद् वा इति किमर्थम्? प्रथमाद् इति किमर्थम् इति तात्पर्यम्। प्रथमाद् इत्युक्ते कः आशयः? सूत्रे नाम तस्यापत्यम् इत्यादि सूत्रे यत् प्रथमोच्चारितं पदं तस्मात् इत्यर्थः। यदि प्रथमादिति न स्यात् तर्हि अपत्यम् इति अपत्यवाचकशब्दात् षष्ठ्यर्थे प्रत्ययः माभूत् इति। नाम तस्य अपत्यं, दशरथस्य अपत्यं पुमान् रामः, दाशरथिः इति वदामः। तत्र अपत्यवाचकात् षष्ठ्यर्थे प्रत्यये अनिष्टं भवति। व्याख्याने उदाहरणानि दत्तानि सन्ति, अग्रे वदिष्यामि। अतः तस्य इति देवदत्तस्य दशरथस्य एवं रूपेण षष्ठ्यन्तं यत् प्रातिपदिकमस्ति तस्मात् तद्धितप्रत्ययो भवेत्, नो चेत् अपत्यवाचकात् प्रत्ययः स्यात् षष्ठ्यर्थे, तथा न भवेदिति। वाग्रहणाद् वाक्यमपि समर्थानां प्रथमाद् वा इति उक्तमस्ति, वा इति कथनात् उपगोः अपत्यम् इति वाक्यमपि भवति। औपगवः इति तद्धितोपि भवति। एवम् उपगोः अपत्यमिति उपग्वपत्यम् इति षष्ठीसमासोऽपि भवति। दैवयज्ञि शौचि वृक्षि सात्यमुग्रि काण्डे विद्धिभ्योऽन्यतरस्याम् इति अग्रे सूत्रं वर्तते। तस्मात् सूत्रात् अन्यतरस्याम् इति पदम् अत्र अनुवर्तते, तेन समासोऽपि। अतः केवलम् औपगवः उपगोः अपत्यम् इत्येव नास्ति, अपि तु उपगोः अपत्यमिति षष्ठीतत्पुरुषसमासोऽपि भवति। अतः उपगोः अपत्यम् औपगवः उपग्वपत्यम् एवं रूपेण वक्तुं शक्यते इति तात्पर्यम्। जातित्वात् नीष् जातेरस्त्रीविषयादयोपधाद् इति अस्ति। तत्तेन सूत्रेण अत्र नीष् भवति। आकृतिग्रहणाजातिः लिङ्गानां च न सर्वभाक् सकृदाख्यातनिर्ग्राह्य गोत्रञ्च चरणैः सह इति अस्ति। अतः गोत्रञ्च चरणैः सह इति तत्र गोत्रार्थे इन् प्रत्ययः अस्ति इति कारणेन जातिवाचकः अयं शब्दो भवति। जातिः इत्युक्ते अत्र लौकिकजातिः नास्ति। जातेरस्त्रीविषयादयोपधादिति स्त्रीप्रत्ययप्रकरणे जातिलक्षणं भिन्नमुक्तमस्ति। गोत्रञ्च चरणैः सह इति अतः गोत्रवाचकशब्दः अत्र अस्ति इति कारणेन जातिवाचकशब्दो भवति औपगव इति। तस्मात् नीष् प्रत्यये औपगवी इति रूपं भवति इति स्त्रीलिङ्गे। एवमेव आश्वपतः अश्वपतेः अपत्यं पुमान् आश्वपतः, दितेः अपत्यं पुमान् दैत्यः, उत्सस्य अपत्यं पुमान् औत्सः, स्त्रियाः अपत्यं पुमान् स्त्रैणः, पुंसः अपत्यं पुमान् पौंस्नः। एवं रूपेण अपत्यार्थे एतानि रूपाणि भवन्ति इति इदानीं मूलम् एतावद् वर्तते तस्यापत्यम् इति सूत्रस्य। इदानीं कृतसन्धेः किम् इति मूले सौत्थितिः इति उक्तं, तद्विषये बालमनोरमायां किमुक्तमस्ति इति
अवलोकयामः। कृतसन्धेः किम् समर्थानां प्रथमाद्वा इत्यधिकारसूत्रस्थसमर्थग्रहणलब्धं कृतसन्धेः इत्येतत् किमर्थमिति प्रश्नः। कृतसन्धेः इति किमर्थं तत्र तस्यापत्यमिति सूत्रवृत्तौ उक्तम् इति चेत् सौत्थितिः इत्येव भवेत्, साउत्थितिः न भवेत् इति उत्तरम् उक्तम्। नाम कृतसन्धेः इति पदं कथं तत्र प्राप्तम् इति चेत्, कृतसन्धेः इति पदं तु समर्थात् इति पदात् लभ्यते, तत्तु पूर्वमेव उक्तं समर्थानां प्रथमाद्वा इत्यत्र उक्तम्। समर्थानां इत्यस्य किं तात्पर्यम् इति चेत् कृतसन्धिकार्यत्वम् इति पूर्वमेव उक्तम्, यतोहि समर्थपदविधिः इति तु अस्ति एव, अतः अत्र कृतसन्धिकार्यत्वम् इति समर्थपदविवक्षितम् इति पूर्वमेव व्याख्यातम्। तस्य किं प्रयोजनम् इति इदानीम् उच्यते। सौत्थितिरिति सुशोभनः उत्थितः सूत्थितः, अत्र उगतिप्रादयः इति सु उत्थित इति प्रादिसमासः, सु उत्थित इति समासे सन्धिः क्रियते, सवर्णदीर्घ्यः सूत्थित इति, सूत्थितस्य अपत्यं सौत्थितिः, सूत्थित शब्दात् तस्यापत्यमित्यर्थे अत इन् सूत्रेण इन् प्रत्यये सौत्थितिः इति भवति। अत इन् सूत्थित ङस् इञ् तद्धितान्तत्वा प्रातिपदिकसंज्ञा प्रातिपदिकसंज्ञायां सुपोधातुप्रातिपदिकयोः इति सुपः लुक्, सूत्थित इ इन् इ इति जातम्। इदानीं तद्धिते श्वचामादेः सूत्रेण आदिवृद्धौ सौत्थित इ यस्येति चेति अकारलोपे सौत्थिति विभक्तिकार्ये सौत्थितिः इति रूपं भवति। कृतसन्धेः इत्यभावे तु, कृतसन्धेः इति नास्ति इति चिन्तयन्तु, तदा सु उत्थित इत्यस्यामेव दशायां, सु उत्थित इति अस्ति, कृतसन्धेः इति पदं नास्ति, समर्थानाम् इति पदं नास्ति, तर्हि सवर्णदीर्घात् परत्वात् आदिवृद्धौ, एतत् पदविभज्यान्वाख्यानपक्षे भवति। सु उत्थित इञ् सु उत्थित इत्यवस्थायामेव सवर्णदीर्घः करणीयो वा आदिवृद्धिः करणीया वा इति चेत्, सवर्णदीर्घापेक्षया आदिवृद्धिः परा भवति, तदा विप्रतिषेधे परं कार्यम् इत्यनेन आदिवृद्धिरेव प्रथमं क्रियते। आदिवृद्धिः आदौ क्रियते चेत् सौ उत्थित इ इति वर्तते, सौ उत्थित इ सौ उत्थित इ इति। इदानीं आवादेशे यचोयवायावः इति आवादेशे साव् उत्थित इ, सा उत्थित इति जातम्, अग्रे इ इन् प्रत्ययः अस्ति, सा उत्थितिः इति रूपं स्यात् इति कृतसन्धेः इत्यभावे। इदानीं पुनः प्रश्नः क्रियते, ननु अन्तरङ्गत्वात् सवर्णदीर्घे कृते
तदुत्तरमेव इन् प्रत्ययः उचितः पराद् अन्तरङ्गस्य बलवत्वात् ननु अन्तरङ्गत्वात् सवर्णदीर्घे कृते ननु अन्तरङ्गत्वात् सवर्णदीर्घे कृते इदानीं सवर्णदीर्घः कर्तव्यो वा आदिवृद्धिः करणीया वा इति प्रश्नः. तस्मिन् सन्दर्भे अन्तरङ्गं भवति सवर्णदीर्घः, यतोहि सु उ इति वर्णद्वयं पदद्वयसम्बन्धिवर्णद्वयमाश्रित्य सवर्णदीर्घः अन्तरङ्गो भवति. आदिवृद्धिः इति अग्रे इञ् प्रत्ययं निमित्तीकृत्य भवति इति कारणेन बहिरङ्गा भवति आदिवृद्धिः. अतः अन्तरङ्गत्वात् आदौ सवर्णदीर्घयो भवति, तदनन्तरमेव तत्र इञ् प्रत्ययः उचितः. नाम सु उत्थित इत्यवस्थायाम् आदौ सवर्णदीर्घयो भवति सवर्णदीर्घानन्तरमेव इञ् प्रत्ययः सु उत्थित इ, तर्हि कोऽपि क्लेशः एव नास्ति. पूर्वं किमुक्तमासीत्? परत्वात् सवर्णदीर्घः इति उक्तम्. इदानीम् अन्तरङ्गत्वात् परत्वात् आदिवृद्धिः इति उक्तं पूर्वम्. इदानीम् अन्तरङ्गत्वात् सवर्णदीर्घः एव भवति इति वदामः, इष्टसिद्धिर्भवति. यतोहि परापेक्षया अन्तरङ्गं बलवत्, पूर्वपरनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति अस्ति. पूर्वापेक्षया परं बलवत्, परापेक्षया अन्तरङ्गं बलवत्, अन्तरङ्गापेक्षया नित्यं बलवत्, नित्यापेक्षया अपवादो बलवान्, एवं रूपेण तत्र परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति उक्तमस्ति. तद्वत् अत्र परापेक्षया अन्तरङ्गं बलवत् खलु. अन्तरङ्गं किं? सवर्णदीर्घ. सवर्णदीर्घे कृते सूत्थित इत्यस्माद् इन् प्रत्यये सौत्थितिः इत्येव रूपं सिद्ध्यति. तर्हि कृतसन्धेः इत्यस्य अपेक्षा एव नास्ति, समर्थानाम् इत्यस्य अपेक्षा एव नास्ति. ततश्च सन्धेः प्राक् तद्धितोत्पत्तेः अप्रसक्तेः, नाम यावत्पर्यन्तं तद्धितोत्पत्तिः न भवति, सवर्णदीर्घो न भवति, तावत्पर्यन्तं तद्धितोत्पत्तिरेव न भवति. यतः इदानीम् अन्तरङ्गत्वा सवर्णदीर्घः एव इत्युक्तम्. अतः सन्धेः प्राक् सन्धिकरणात् पूर्वं तद्धितप्रत्ययः एव न उत्पद्यते. अतः कृतसन्धेः इत्यस्य का अपेक्षा? सन्धिं कृत्वैव तद्धितप्रत्ययं कुर्मः. अन्तरङ्गत्वा सवर्णदीर्घः एव आदौ भवति, अतः पुनः तद्वक्तुं कृतसन्धेः इति किमर्थं? व्यर्थं खलु. इत्यतः अकृतव्यूहाः पाणिनीयाः इति. अकृतव्यूहाः पाणिनीयाः इति परिभाषा अस्ति. अतः मूले किमुक्तम्? अकृतव्यूहपरिभाषया सावुत्थितिर्माभूत् इति. अकृतव्यूहपरिभाषा वर्तते. एतावत्पर्यन्तम् अवगतमस्ति? प्रश्नः अवगतः? कोऽपि अस्ति चेत् पृच्छन्तु. नाम इदानीम् अन्तरङ्गत्वात् सवर्णदीर्घे सन्धिः कृतः एव भवति, अतः कृतसन्धेरेव तद्धितोत्पत्तिर्भवति इति कारणेन कापि विप्रतिपत्तिरेव नास्ति, क्लेश एव नास्ति. तर्हि कृतसन्धेः इति पुनः किमर्थं? समर्थानाम् इति पदं किमर्थम् इति आशय. तर्हि उच्यते अकृतव्यूहपरिभाषा काचित् वर्तते. अकृतव्यूहाः पाणिनीयाः इति. अकृतव्यूहाः पाणिनीयाः. न विशिष्टः कृतः ऊहः येषां ते अकृतव्यूहाः पाणिनिशिष्याः इति. तस्य आशयः निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति पाणिनीयाः इत्यर्थः. नाम अस्य निमित्तम् अग्रे विनङ्क्ष्यति, अद्ये अग्रे विनष्टं भविष्यति इति
ये इदानीमेव जानन्ति, तर्हि तादृशं कार्यं न कुर्वन्ति। इदानीम् उदाहरणार्थं वयम् अनेन मार्गेण गच्छामश्चेत् अवश्यं तत्र वयं पतामः, अथवा तत्र प्राणिनः आगच्छन्ति, अस्मान् मारयन्ति, हिंसां कुर्वन्ति इति वयं यदि पूर्वमेव जानीमः तर्हि तेन मार्गेण गच्छामः वा? न गच्छामः, अन्येन मार्गेण गच्छामः। यतोहि वयं पूर्वमेव जानीमः अनेन मार्गेण गम्यते चेत् अवश्यं क्लेशः भविष्यति। नाम निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यम् इदानीमेव न कुर्मः। नाम अनेन मार्गेण इदानीं गमिष्यामश्चेत् अथवा अग्रे गमिष्यामश्चेत् अवश्यम् अस्माकं क्लेशो भविष्यति इति यदि वयं पूर्वमेव ज्ञास्यामः, जानीमः, तर्हि तेन मार्गेण न गच्छामः, इदानीमेव न गच्छामः, भिन्नेन मार्गेण गच्छामः। यदि न ज्ञायते सः विषयः अपरः, परन्तु यदि ज्ञायते पूर्वमेव, पूर्वमेव वयं जानीमः कोऽपि क्लेशः अस्ति इति वयं जानीमः, तदा तु तेन मार्गेण न गच्छामः, तत् कार्यं न कुर्मः। तद्वत् निमित्तं विनाशोन्मुखं दृष्ट्वा, अग्रे अस्य कार्यस्य निमित्तं नष्टं भविष्यति इति इदानीम् एव यदि जानीमः तर्हि तादृशं कार्यम् इदानीमेव न कुर्मः। किं तत् अत्र इति चेत् तत्र उच्यते अन्तरङ्गपरिभाषायाः अपवादभूतया अकृतव्यूहपरिभाषया सन्धेः प्रागेव प्रत्ययः स्यात्। नाम अन्तरङ्गपरिभाषायाः अपि अपवादभूता काचित् परिभाषा अस्ति। नाम पराद् अन्तरङ्गं बलवदिति उक्तम्, परन्तु अन्तरङ्गेपि काचित् परिभाषा अन्तरङ्गपरिभाषामपि बाधते। का परिभाषा इत्युक्ते असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषाम् अकृतव्यूहाः पाणिनीयाः इति परिभाषा बाधते। सा तया परिभाषा किं सिद्ध्यति इति चेत् इदानीमस्ति अन्तरङ्गपरिभाषायाः अपि अपवादभूतया अकृतव्यूहपरिभाषया सन्धेः प्रागेव प्रत्ययः स्यात्। नाम सन्धिकरणात् पूर्वमेव प्रत्ययो भवति, नाम सु उत्थित इत्यवस्थायामेव इञ् प्रत्ययो भवति। सूत्थित इति पूर्वं किमुक्तम्? अन्तरङ्गत्वात् सवर्णदीर्घयो भवति आदौ, सूत्थित इत्यस्मात् इञ् प्रत्ययो भवति इति पूर्वम् उक्तमासीत्। इदानीम् अकृतव्यूहपरिभाषया सन्धेः पूर्वम् एव तद्धितप्रत्ययो भवति। तद्धितप्रत्ययः भवति चेत् आदिवृद्धिः भवति, तर्हि सा उत्थितिः इति दोषः अस्ति इति वदति। ततश्च नाम इदानीं सन्धेः प्रागेव यदि प्रत्ययो जातः, ततश्च आदिवृद्ध्यपेक्षया अन्तरङ्गोऽपि सवर्णदीर्घः। आदिवृद्धेः अपेक्ष उत्थित इन् इत्यवस्थायाम् आदिवृद्धिः आदौ करणीया वा सवर्णदीर्घः आदौ करणीयो वा इति सन्धेः आदिवृद्ध्यपेक्षया अन्तरङ्गः सवर्णदीर्घः इति पूर्वमेव उक्तम्। अन्तरङ्गोऽपि सवर्णदीर्घः अकृतव्यूहपरिभाषया आदिवृद्धेः प्राक् न प्रवर्तते। आदिवृद्धेः पूर्वं सवर्णदीर्घः न प्रवर्तते। कया परिभाषया? अकृतव्यूहपरिभाषया। कथं तत् इति चेत् वदामि। नाम एवञ्च सवर्णदीर्घात् प्रागेव आदिवृद्धौ, नाम सवर्णदीर्घापेक्षया आदावेव इदानीम् अकृतव्यूहपरिभाषया आदिवृद्धिः भवति चेत् सौ उत्थित इ इति जातम्, आवादेशे साव् उत्थित सावुत्थित इत्यस्मात् इन् प्रत्यये सावुत्थितिः इति स्यादिति भावः। इदानीं प्रश्नः, अकृतव्यूहपरिभाषा अत्र कथं प्रवर्तते? सौत्थितिः इति रूपसाधनसन्दर्भे सावुत्थितिः इति प्राप्यते इति उक्तं खलु, अत्र अकृतव्यूहपरिभाषा कथं प्रवर्तते इति चेत् इदानीं सवर्णदीर्घस्य निमित्तं किम्? सु उत्थित खलु, यतोहि उकारस्य अकः अग्रे सवर्णे अचिपरे
दीर्घः सूथित इति, सूथित इति जातम्। इदानीं तस्य ऊकारस्य नाशः क्रियते आदिवृद्ध्या। यदि पश्यन्तु आदौ सवर्णदीर्घः कृतः, सू उत्थित इति सवर्णदीर्घे सू इति ऊकारो जातः। ऊकारानन्तरम् ऊकारः तथैव तिष्ठति वा? नास्ति। अग्रे इञ् प्रत्ययः भवति चेत् ञित् प्रत्ययं निमित्तीकृत्य तद्धिते श्वजामादेः इति आदिवृद्धिः भवति। आदिवृद्धिः भवति चेत् इदानीं सवर्णदीर्घस्य निमित्तमेव नष्टम्। सौत्थितिः इति भवति खलु, तर्हि सौ इत्यत्र वस्तुतः कः वर्णः अस्ति इत्येव न ज्ञायते इदानीम्। अर्थात् सवर्णदीर्घस्य निमित्तं नष्टम्। आदिवृद्धिः अग्रे यदि भविष्यति तर्हि सवर्णदीर्घस्य निमित्तमेव नष्टं भविष्यति इति अकृतव्यूहपरिभाषया निमित्तं विनाशोन्मुखं नाम सवर्णदीर्घस्य निमित्तम् अग्रे आदिवृद्ध्या नाश्यते इति इदानीमेव ज्ञात्वा वयं तत्र सवर्णदीर्घमेव न कुर्मः, तत्प्रयुक्तं कार्यं न कुर्मः, न वृद्धि आदिवृद्धिं न कुर्मः। तर्हि सु उत्थित इत्येव अस्ति अकृतव्यूहपरिभाषया निमित्तं विनाशोन्मुखं दृष्ट्वा, नाम सवर्णदीर्घस्य निमित्तविनाशं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्मः इति तत्र अग्रे अस्ति, स्पष्टं भविष्यति। अग्रे अग्रे अस्ति, तद् योजयामि। यदि सवर्णदीर्घो न स्यात् तदा सु उत्थित इत्यवस्थायां सकारादुकारस्य वृद्ध्या औकारे सति सवर्णदीर्घनिमित्तस्य अकः विनाशः स्यात् इति सम्भावनया अकृतव्यूहपरिभाषायाः प्रवृत्तेः इति कथञ्चित् योज्यम् इति अग्रे अस्ति। सकारादुकारस्य वृद्ध्या औकारे, तद् वदिष्यामि। नाम सवर्णदीर्घनिमित्तस्य अकः विनाशो भवति। निमित्तविनाशः केन क्रियते इति आदिवृद्ध्या क्रियते। इतः पूर्वं किम् उक्तमासीत् इत्युक्ते अन्तरङ्गपरिभाषया आदौ सवर्णदीर्घो भवति इति उक्तमासीत्। इदानीम् अकृतव्यूहपरिभाषया तत्र आदावेव सन्धेः प्रागेव आदिवृद्धिः भवति इति उक्तं, कथम् इति इदानीं विचारः क्रियते। अकृतव्यूहपरिभाषा अत्र कथं प्रवर्तते इत्युक्ते सु उत्थित इत्यवस्थायां इदानीं सवर्णदीर्घो वा आदिवृद्धिर्वा इति चेत्, यदि आदिवृद्धिः क्रियते तर्हि सवर्णदीर्घस्य निमित्तं विनश्यति, निमित्तं विनष्टं भवति, तर्हि वयम् आदिवृद्धिमेव न कुर्मः। आदिवृद्धिं न कुर्मश्चेत् निमित्तं सवर्णदीर्घनिमित्तस्य अकः विनाशः स्यात् इति सम्भावना। यदि आदिवृद्धिः आदौ प्रवर्तेत तर्हि सवर्णदीर्घस्य विनाशः स्यात्, सवर्णदीर्घनिमित्तस्य विनाशः स्यात् इति सम्भावनया अकृतव्यूहपरिभाषायाः प्रवृत्तिः वक्तव्या। अतः अकृतव्यूहपरिभाषया तत्प्रयुक्तं कार्यं न कुर्मः इति चेत् इदानीं सवर्णदीर्घस्य निमित्तम् अग्रे विनश्यति इति अस्ति। तर्हि सवर्णदीर्घात् पूर्वमेव आदिवृद्धौ आवादेशे साव उत्थिति सा उत्थितिः इति भवेत् अकृतव्यूहपरिभाषया इति तात्पर्यम् उक्तम्। न च इञि सति सु उत्थित इन् इति अस्ति, इञ् प्रत्ययः कृतः, इञि सति कृते सवर्णदीर्घे
सवर्णदीर्घः कृतः, तर्हि सूत्थित इति जातम्। इदानीम् आदिवृद्धिः क्रियते चेत् सवर्णदीर्घस्य निमित्तस्य विनाशः इति उक्तं खलु, अतः आदिवृद्धिमेव न कुर्मः इति उक्तमासीत्। आदिवृद्धिः न क्रियते चेत् आदौ तदेव इनि सति कृते सवर्णदीर्घे ऊकारस्य जायमानया वृद्ध्या। सवर्णदीर्घ आदौ क्रियते चेत् कस्य वृद्धिः? ऊकारस्य वृद्धिः। ऊकारस्य जायमानया वृद्ध्या सवर्णदीर्घनिमित्तस्य कस्यचित् विनाशाभावात्, सवर्णदीर्घनिमित्तस्य कस्यचित् विनाशाभावात् यदि आदौ सवर्णदीर्घ क्रियते ऊकारः भवति, ऊकारस्य आदिवृद्धिः भवति चेत् सवर्णदीर्घनिमित्तविनाशः कुत्र भवति? सवर्णदीर्घस्य निमित्तं किम्? उ खलु, उ पूर्वमपि ऊकारः अनन्तरमपि ऊकारः, सः ऊकारः इदानीं नास्ति एव। सवर्णदीर्घः क्रियते चेत् ऊकारः भवति, ऊकारस्य स्थाने वृद्धिः खलु। तर्हि सवर्णदीर्घनिमित्तस्य कस्यचिदपि विनाश एव न भवति खलु, तर्हि कथम् अकृतव्यूहपरिभाषायाः अत्र प्रवृत्तिः इति न च वाच्यम्? यदि सवर्णदीर्घः न स्यात्, यदि सु उत्थित इत्यत्र सवर्णदीर्घः यदि न स्यात् तदा सु उत्थित इत्यवस्थायां, नाम यदि अन्तरङ्गपरिभाषया आदौ सवर्णदीर्घः इति उक्तमासीत्, इदानीम् अन्तरङ्गपरिभाषया यदि सवर्णदीर्घो न स्यात् तर्हि किं भवति? सु उत्थित इत्यवस्थायां सकाराद् अग्रे विद्यमानस्य सु इत्यत्र उकारस्य आदिवृद्ध्या औकारे सौ इति औकारे सवर्णदीर्घनिमित्तस्य अकः विनाशः इति। सु इति उकारस्य आदिवृद्धिः भवति चेत्, प्रथमं वृद्धिः भवति चेत् तत्र सवर्णदीर्घस्य निमित्तस्य विनाशो भवति, नाम अकः विनाशो भवति इति सम्भावनया अकृतव्यूहपरिभाषायाः सञ्चारः करणीयः इति आशयः। वस्तुतस्तु इदानीं वास्तविकं वदति अकृतव्यूहपरिभाषा नास्त्येव, अकृतव्यूहाः पाणिनीयाः इति यद्यपि परिभाषेन्दुशेखरे महान् विचारः कृतः, तथापि इयं परिभाषा नास्त्येव। वस्तुतः भाष्ये क्वापि अव्यवहृतत्वात् प्रत्युत भाष्यविरुद्धत्वाच्च, भाष्ये क्वापि इयं परिभाषा नोक्ता, पुनः भाष्ये एव नोक्तं चेत् भाष्यविरुद्धमपि भवति। यदि इयं परिभाषा अस्ति इति केनचित् उच्यते तर्हि भाष्यविरुद्धमपि भवति, अतः भाष्ये कुत्रापि अस्याः परिभाषायाः व्यवहारो न कृतः। तादृशपरिभाषां स्वीकृत्य यदि समाधानं वदामः तर्हि भाष्यविरुद्धमपि भवति, अतः भाष्यविरुद्धत्वात् भाष्ये कुत्रापि अव्यवहृतत्वात् एषा अकृतव्यूहाः पाणिनीयाः इति परिभाषा नास्त्येव। तर्हि तत्र कोऽपि इदानीं क्लेशः नास्ति। विप्रतिषेधे परं कार्यम् इति सूत्रभाष्ये हि परादन्तरङ्गं बलीयः इत्युक्त्वा सौत्थितिः इत्यत्र कथं तर्हि समाधानम्? सौत्थितिः इत्यत्र परामपि आदिवृद्धिं बाधित्वा अन्तरङ्ग एकादेशः इत्युक्तम्। अन्तरङ्गः एकादेश एव भवति, तर्हि अत्र कः क्लेशः? तर्हि कृतसन्धेः इति मास्तु, समर्थानामिति मास्तु, तर्हि यतो हि क्लेशः नास्ति खलु, तर्हि समर्थानामिति किमर्थं, कृतसन्धेः इति किमर्थम् इति चेत् पदस्य विभज्यान्वाख्यानपक्षे, पदस्य विभज्यान्वाख्यानपक्षः इति कश्चन अस्ति, पदं पदं विभज्य तत्र अन्वाख्यानं शब्दसाधुत्वसाधनं, तस्मिन् पक्षे नाम यथा रामो गच्छति इति वदामः, तत्र पदं पदं विभज्य सन्धिः क्रियते नाम वाक्यान्वाख्यानपक्षः इत्यपि वक्तुं शक्यते।
नाम द्वयोः पदयोः निमित्तीकृत्य निमित्तं मत्वा तत्र अन्वाख्यानं क्रियते शब्दसाधुत्वम् अन्वाख्यायते यथा रामो गच्छति इत्यत्र रामः गच्छति इति वदामः तर्हि रामः इति पृथक्पदं गच्छति इति पृथक्पदम् तर्हि रामः इति विसर्गो जातः खलु गच्छति इति अग्रे अस्ति खलु तर्हि रामो इति इदानीं विसर्गस्य ओकारः कथं भवति इति चेत् अत्र वाक्यान्वाख्यानपक्षः क्रियते नाम सम्पूर्णं वाक्यमादाय रामो गच्छति राम गच्छति एव राम सु गच्छति एवं वाक्यम् आदाय तत्र ससदुशोरुः उत्तरकारः उकारः रामो एवं रूपेण प्रक्रिया क्रियते रामो गच्छति इति तद्वदत्रापि यद्यपि समासे संहिता नित्या वर्तते संहितैकपदे नित्या नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपेक्षते इति समासे तु संहिता सन्धिः नित्यः तर्हि सु उत्थित इन् इति प्रसङ्गः एव वस्तुतः नास्ति परन्तु यदा पदविभज्यान्वाख्यानपक्षः भवति तस्मिन् सन्दर्भे सु उत्थित इन् इति वक्तुं शक्यते तस्मिन् सन्दर्भे एव प्रश्नः पदस्य विभज्यान्वाख्यानपक्षे सु उत्थित इति स्थिते परत्वात् आदिवृद्धिः प्राप्ता अन्तरङ्गत्वात् एकादेशः इति कैयटः वस्तुतः सवर्णदीर्घः करणीयो वा वृद्धिः करणीया वा इति चेत् परत्वाद् वृद्धिः प्राप्ता परन्तु अन्तरङ्गत्वात् एकादेशयो भवति अतः सूत्थित इत्यस्मादेव इञ् प्रत्ययः आदिवृद्धिः सौत्थितिः इति सिद्ध्यति इति तत्र साधितम् अकृतव्यूहपरिभाषासत्वे तदसङ्गतिस्पष्टैव अकृतव्यूहपरिभाषा अस्ति चेत् तत्र अन्तरङ्गत्वात् सवर्णदीर्घः आदौ भवति इति वक्तुं न शक्यते तर्हि कैयटेन यत् समाधानमुक्तं तदसङ्गतं स्यात् तदयुक्तं स्यात् अतः अकृतव्यूहपरिभाषा नास्त्येव इति उक्तम् सेदुष इत्यादौ अकृतव्यूहपरिभाषाफलस्य अन्यथासिद्धिस्तु तत्र तत्र प्रपञ्चिता इत्येव आस्तां तावत् तर्हि सेदुष इत्यादौ अकृतव्यूहपरिभाषायाः यत् फलमुक्तं प्रयोजनमुक्तं तर्हि तस्य का स्थितिः इति चेत् तत्र भिन्नरूपेण तत्र समाधानमुक्तम् इति इदानीम् आस्तां तावत् तस्य विचारः इदानीं मास्तु विस्तरस्तु शब्देन्दुशेखरे ज्ञेयः इतोपि विस्तरेण शब्देन्दुशेखरे प्रतिपादितम् इति उक्तम् एतावत्पर्यन्तं बालमगम इदानीं तत्त्वबोधिन्यां किमुक्तं कृतसन्धेः किमिति अन्तरङ्गत्वात् सन्धौ कृतायाम् इति उक्तमस्ति तत्र अन्यः पाठः द्रष्टव्यः सन्धौ कृतायामिति न भवति सन्धौ कृते कृतायामिति स्त्रीलिङ्गनिर्देशो वर्तते कदाचित् मुद्रणदोषः स्यादिति भावयामि कृतायां कदाचित् पुस्तकान्तरे स्यात् तत्रापि एवमेव अस्ति वृद्धसन्धौ कृते
भवेत् तदा अन्तरङ्गत्वात् सन्धौ कृते अन्तरङ्गत्वात् सवर्णदीर्घः आदौ क्रियते तदुत्तरमेव प्रत्ययः भविष्यति अनन्तरमेव सूत्थित इत्यस्मादेव इञ् प्रत्ययो भविष्यति इति अधिकारसूत्रस्थं समर्थपदग्रहणं किमर्थम् नाम अन्तरङ्गत्वात् सवर्णदीर्घ एव आदौ भवति खलु तस्मादेव इन् प्रत्ययो भवति खलु तर्हि सौत्थितिः इति इष्टमेव सिद्ध्यति खलु तर्हि समर्थग्रहणं किमर्थम् इति प्रश्नः अकृते इति अकृतव्यूहपरिभाषया सावुत्थितिर्मा भूत् इति उक्तम् इयञ्च परिभाषा समर्थग्रहणेन ज्ञापिता इति हरदत्तादयः नाम केचन किं वदन्ति अकृतव्यूहपरिभाषा समर्थग्रहणेनैव ज्ञापिता नाम समर्थानां प्रथमाद्वा इति समर्थग्रहणं व्यर्थं खलु इदानीं यदि अन्तरङ्गत्वात् कृतसन्धेः एव सूत्थित इति शब्दात् यदि इन् प्रत्ययः स्यात् तर्हि समर्थग्रहणं व्यर्थं तर्हि व्यर्थं सत् किं ज्ञापयति अकृतव्यूहाः पाणिनीयाः इति परिभाषां ज्ञापयति तर्हि एषा परिभाषा अस्ति चेत् तत्र आदौ सवर्णदीर्घो न भवति आदौ वृद्धिः प्राप्यते वृद्धिः प्राप्यते चेत् सा उत्थितिः इति स्यात् तन्मा भूत् इति हेतोः समर्थानाम् इति उक्तं कृतसन्धेः इति उक्तम् इति तत्र हरदत्तादयः वदन्ति लोकतस्सिद्धा इत्यन्ये अकृतव्यूहाः पाणिनीयाः इति परिभाषा तत्र समर्थग्रहणेन न सिद्धा अपि तु लोकतस्सिद्धा इति नाम लौकिकव्यवहारेण सिद्धा यथा व्यवहारे इदानीं मया उक्तम् अनेन मार्गेण गम्यते चेत् अग्रे अस्माकं विनाशः भविष्यति इति यदा पूर्वमेव जानीमः तर्हि न गच्छामः इति यथा लौकिकव्यवहारो वर्तते तद्वत् इयं परिभाषा अपि लौकिकव्यवहार व्यवहारेण एव सिद्ध्यति इति अन्ये केचन सावुत्थितिर्मा भूदिति अन्तरङ्गपरिभाषायाः अपवादभूतया अकृतव्यूहपरिभाषया अकृतसन्धेरेव प्रत्ययः स्यात् नाम सु उत्थित इञ् इति सन्धेः प्रागेव इञ् प्रत्ययः स्यात् येन आदिवृद्धौ सा उत्थितिः स्यात् इति आशयः तन्निवारणाय नाम सर्वमेव तद्धितप्रत्ययस्य निवारणाय समर्थग्रहणम् अधिकारसूत्रस्थम् आवश्यकम् समर्थानां प्रथमाद्वा इति सूत्रे समर्थग्रहणम् आवश्यकम् इति भावः यद्यपि तत्र सामर्थ्यं परिनिष्ठितत्वम् इति अविशेषेण उक्तं तत्र सामर्थ्यं नाम परिनिष्ठितत्वम् इति सामान्यरूपेण उक्तं तथापि ज्ञाप्रातिपदिकांशे एव परिनिष्ठितत्वं नाम ज्ञाप्रातिपदिकांशे एव प्रातिपदिकांशे एव तत्र परिनिष्ठितत्वम् उक्तम् न तु सुविशिष्टे इत्यवधेयम् सुविशिष्टे परिनिष्ठितत्वम् इति न स्वीकरणीयं प्रातिपदिकपर्यन्तमेव परिनिष्ठितत्वं स्वीकरणीयं सामर्थ्यं परिनिष्ठितत्वम् इति उक्तं परिनिष्ठितत्वं नाम किम् इत्युक्ते व्यवहारे प्रयोक्तुं योग्यत्वं तत् किं भवति इत्युक्ते सुबन्तमेव भवति खलु केवलं प्रातिपदिकं न भवति खलु इति चेत् तथा नास्ति अत्र सामर्थ्यं नाम परिनिष्ठितत्वं परिनिष्ठितत्वं नाम प्रातिपदिकमित्यर्थः न तु सुबन्तं तथा चेत् किं भवति यदि परिनिष्ठितत्वं सुबन्तमिति चेत् दोषः पुनः सुबन्तादपि तद्धितोत्पत्तिः स्यात् सुबन्तः इत्युक्ते सुबन् परिनिष्ठितरामः इति विसर्गान्तात् पदादपि अपत्यार्थे पुनः प्रत्ययः स्यात् नाम दशरथस्य अपत्यं पुमान् इति दशरथस्य इति षष्ठ्यन्तात् दशरथस्य प्लस् इन् इति स्यात् षष्ठ्यन्तात् तत्र तद्धितप्रत्ययः स्यात् तथा नास्ति तदेव उच्यते तत्र परिनिष्ठितत्वं नाम प्रातिपदिकांशपर्यन्तमेव सीमितमस्ति सुबन्तपर्यन्तं नास्ति नो चेत् सुबन्तात् तद्धितोत्पत्तिः इति कृत्वा पुनः तत्र औपगवः इत्यस्मात् पुनः प्रत्ययः स्यात् दण्डिमान् इत्यादिशब्दात् पुनः प्रत्ययः स्यात् अतः तेन औपगवः दण्डिमान् इत्यादिसिद्धं प्रातिपदिकपर्यन्तमेव परिनिष्ठितत्वम् इति उक्तमिति हेतोः
समर्थाना समर्थात इत्युक्ते कृतसन्धेः परिनिष्ठितात् शब्दात् तद्धितप्रत्ययो भवति इति तात्पर्यम्। अन्यथा यदि एवं नोच्यते परिनिष्ठितत्वं नाम प्रातिपदिकपर्यन्तमेव यदि सीमितं न स्यात् सुबन्तपर्यन्तमिति गच्छेत् तर्हि औपगवदण्डिमान् इत्यादि स्यात्। नाम औपगव इत्यस्मात् औपगवदण्डिमान् इत्यादि स्यात्। तत्र अश्विमानन् इत्यादि निर्देशश्च इह लिङ्गम् आश्विनीरुपदधाति इति तत्र अश्विमानन् इति उक्तमस्ति। नाम अश्वी इति मन्त्रः यस्मिन् अश्वी इति शब्दः यस्मिन् मन्त्रे वर्तते सः अश्विमान् अश्विमान् अस्य अस्ति इति तत्र आश्विनीः उपदधाति इति उक्तं। न तु प्रत्ययस्य लुकि आश्विनीः इति वैदिकप्रक्रिया अस्ति। तत्र अश्विमानन् इति निर्देशश्च इह लिङ्गम्। यदि तु पामादिगणे विश्वग् विश्वगित्युत्तरपदलोपश्चाकृतसन्धेः इत्यत्र अकृतसन्धिग्रहणेन परिनिष्ठितात् तद्धितोत्पत्तिः इत्यभ्युपगम्यते तर्हि व्यर्थमेव समर्थग्रहणमित्याहुः। नाम परिनिष्ठितात् तद्धितोत्पत्तिः इति यदि उच्यते तर्हि समर्थानामिति वस्तुतः नावश्यकं, यतोहि तत्र लोमादिपामादिपिच्छादिभिश्शनैलचः इत्यत्र पामादिगणे विश्वगित्युत्तरपदलोपश्चाकृतसन्धेः इति एकं गणसूत्रं कृतं। तत्र विश्वग् अस्य अस्ति इति द्विषुणः इति रूपं साधितं। विश्वग् अस्य अस्ति इति द्विषुणः इति तत्र विश्वक् अस्य अस्ति विषु अञ्च अकृतसन्धेः इति उक्तं। विषु अञ्च विश्वञ्च इति करणीयं, परन्तु अकृतसन्धेः इति तत्र उक्तं। यदि समर्थानामिति न स्यात् तर्हि अकृतसन्धेरपि भवितुमर्हति, अतः समर्थानामिति सर्वत्र वर्तते। नाम कृतसन्धेः इति सर्वत्र वर्तते, परन्तु विषुणः इत्यत्र अकृतसन्धेः एव इष्टम्, अतः तद्गणसूत्रे पृथक्तया अकृतसन्धेः नाम उत्तरपदलोपो भवति अकृतसन्धेः विषुशब्दात् न प्रत्यये विषु न णत्वे विषुणः इति रूपं सिद्ध्यति इति तत्र साधितम्। अतः परिनिष्ठितात् तद्धितोत्पत्तिः इत्युक्ते तत्र कृतसन्धेः इत्येव तात्पर्यं, कृतसन्धिपर्यन्तमेव तात्पर्यं। तेन सूत्थित इत्यस्मादेव तद्धितप्रत्ययो भवति इति। अतः तत्र वस्तुतः एवं स्वीक्रियते चेत् समर्थानां प्रथमाद्वायितसूत्रे समर्थग्रहणं नावश्यकमिति तात्पर्यम्। एवमेव अग्रे समर्थपरिभाषयानेह वस्त्रम् उपगोरपत्यं चैत्रस्य इति उक्तं बालमनोरमायाम्। अत्र उपगुशब्दात् अपत्ये अण् न भवति, उपगुशब्दात् अपत्ये अण् न भवति। किमर्थम्? उपगोः वस्त्रेण एव अन्वयात्, उपगुशब्दस्य अपत्येन सह अन्वयो नास्ति, उपगुशब्दस्य वस्त्रशब्देनैव अन्वयः। यद्यपि तत्सम्बन्ध्यपत्ये प्रत्ययविधानात् इह च अपत्यस्य तच्छब्दवाच्योपगुसम्बन्धाभावादेव अत्र प्रत्ययस्य न प्रसक्तिः। वस्तुतः तस्यापत्यम् इत्यस्य कः अर्थः? तत्सम्बन्ध्यपत्यमेव खलु, कस्यापि अपत्यम् इति अर्थे तत्र प्रत्ययो भवति वा? स्वाभाविकतया न भवत्येव।
तर्हि पुनः समर्थपरिभाषायाः का आवश्यकता इति चेत् तदेव उच्यते, रुद्धस्य औपगवम् इत्यादि वारणाय सामर्थ्यम् एकार्थीभावलक्षणम् अवश्यम् आश्रयणीयम् इति. नाम वस्तुतः तस्यापत्यम् इति केवलं सूत्रेणैव तत्सम्बन्ध्यपत्ये प्रत्ययो भवति इति सिध्यति. अत्र तु उपगोः अपत्यम् इति, अत्र वस्त्रमुपगोः अपत्यं चैत्रस्य इति वाक्ये तस्यापत्यमिति सूत्रं स्वतः एव न प्रवर्तते. किमर्थमिति चेत् उपगुसम्बन्ध्यपत्यम् अत्र नास्ति, यतोहि उपगोः वस्त्रं चैत्रस्य अपत्यम् इति अत्र परस्परम् उपगुसम्बन्ध्यपत्यमिति अर्थः नास्ति एव. अतः अपत्यस्य तच्छब्दवाच्योपगुसम्बन्धाभावादेव, नाम अपत्यं चैत्रस्य इति वाक्ये विद्यमानस्य अपत्यशब्दस्य, वस्त्रमुपगोः इत्यत्र विद्यमानस्य उपगुशब्दस्य च परस्परं सम्बन्ध एव नास्ति. अतः सम्बन्धाभावात् तत्सम्बन्ध्यपत्यमिति वक्तुमेव न शक्यते. अतः स्वतः एव प्रत्ययस्य अप्रसक्तौ समर्थपदविधिः इति समर्थपरिभाषायाः अत्र का अपेक्षा इति चेत्, सत्यं वस्तुतः अत्र नापेक्षितं, परन्तु रुद्धस्य औपगवम् इत्यादि वारणाय, नाम रुद्धस्य उपगोः अपत्यम् इत्यर्थे तत्र रुद्धस्य औपगवमिति प्रयोगः न भवेत्. नाम उपगोः इत्यस्य विशेषणमस्ति रुद्धस्य इति. इदानीम् उपगोः नाम रुद्धस्य उपगोः अपत्यम् इत्यर्थे औपगवं नाम रुद्धस्य औपगवम् इति भवति वा इति चेत् न, रुद्धस्य औपगवम् इति न भवति. तद्वारणार्थमेव तत्र समर्थपरिभाषा आवश्यकी, नाम एकार्थीभावसामर्थ्यं तदर्थमेव अङ्गीकरणीयं, यतोहि तत्र रुद्धशब्दस्य औपगवम् इति शब्दे अन्वयो न भवति. औपगवम् इत्यत्र विद्यमानस्य उपगोः इत्यस्य रुद्धस्य च सम्बन्धो नास्ति, यतोहि सविशेषणानां वृत्तिर्न, वृत्तस्य विशेषणयोगो न इति समर्थपदविधिः इति सूत्रभाष्ये भाष्यकारेण उक्तम्. अत एव तत्र एवमेव रुद्धस्य राजपुरुषः इत्यादौ रुद्धस्य इत्यस्य राज्ञः इत्यत्र अन्वयो न भवति, एवं रूपेण बहुविचाराः तत्र भाष्ये कृताः. अतः रुद्धस्य औपगवमिति प्रयोगवारणाय तत्र समर्थपरिभाषा अवश्यम् आश्रयणीया, केवलं वस्त्रमुपगोः अपत्यं चैत्रस्य इत्यर्थं नास्ति. अत्र तु कथञ्चित् तत्सम्बन्ध्यपत्याभावात् वक्तुं शक्यते समाधानं, परन्तु रुद्धस्य औपगमम् इत्यादिषु अवश्यं तत्र तद्धितप्रत्ययो भवेत्, येन रुद्धस्य इत्यस्य अन्वयः कुत्र इत्येव संशयः स्यात्. वस्तुतः रुद्धस्य इत्यस्य अन्वयः उपगोः इत्यत्र वर्तते, परन्तु औपगवमिति कुर्मश्चेत् तत्र औपगवमिति तद्धितप्रत्ययविशिष्टं पदं भवति, वृत्तिः भवति, तद्धितः इति वृत्तिः. वृत्तौ विद्यमानस्य पदस्य एकदेशस्य रुद्धस्य इत्यत्र अन्वयो न भवति, रुद्धस्य इत्यस्य उपगो इत्यत्र अन्वयो न भवति, यतोहि औपगवमिति पृथक् समस्तं पदमस्ति, तस्य कुत्रचित् अन्यत्र व्यस्ते अन्वयो न भवति, एकदेशस्य समुदायस्य एव अन्वयो वक्तव्यः. अतः रुद्धस्य औपगमम् इत्यादि रूपं न स्यात्, तन्निमित्तम् अवश्यं समर्थपरिभाषा आवश्यकी इति तस्य तात्पर्यम्. एवं तत्र तत्त्वबोधिन्यां तु अस्मिन् विषये किमपि नोक्तम्, अतः एतावत्. कोऽपि प्रश्नः अस्ति? महोदय, मम समीपे तत्त्वबोधिनी नास्ति, किन्तु अपगवः दण्डिमान् इति उक्तं तत्र. औपगवः औपगवः दण्डिमान् विषयः कः? तदेव परिनिष्ठितम् इत्युक्ते उदाहरणमस्ति, परिनिष्ठितं नाम सुबन्तं नास्ति,
परिष्ठितं प्रातिपदिक नाम प्रातिपदिकांशपर्यन्तम् इति। तत् अस्तु अस्तु एवं ज्ञातम् सुबन्तात् वस्तुतः सुबन्तात् तद्धितोपि उच्यते, परन्तु पूर्वमे उक्तं खलु सुप्शिरस्कात् प्रातिपदिकात् इति उक्तम्। सुप्शिरस्कात् प्रातिपदिकात् तद्धितोत्पत्तिः इति तस्य तात्पर्यम्। अस्तु सम्यक् अनन्तरं कोऽपि प्रश्नः अस्ति? तत्र अग्रे कानिचन सूत्राणि एवमेव सन्ति, तत्र दीर्घव्याख्यानं वर्तते, अनन्तरं तु क्लेशो नास्ति। तत्र केवलम् अपत्याधिकारे अत इन् पर्यन्तम् एवं दीर्घव्याख्यानं वर्तते, पुनः पुनः अत्र पठनीयं भवेत्, येन किञ्चित् प्रौढाः विचाराः अपि भवद्भिः अवगम्येरन्। कोऽपि प्रश्नः अस्ति? नास्ति मम तु नास्ति ओके, तर्हि अग्रे मङ्गलवासरे पुनः मिलामः। सारदा